अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। वर्णिवेशरमणीयदर्शनं मन्दारश्रीराजाम्बुजं पूजितं सुरनरोत्तमेन धर्मनन्दनमहं विचिन्तये। ऐतरेयोपनिषदि क्रमप्राप्तः चतुर्थः खण्डः। तत्र पुरुषस्य प्रथम द्वितीय तृतीय जन्मनां निरूपणम्। पुरुषो वै अयमादितो गर्भो भवति यदेतद्रेतः तदेतत् सर्वेभ्यो अंगेभ्यस्तेजस्सम्भूतम् आत्मन्येव आत्मानं बिभर्ति तद्यदा स्त्रियां सिञ्चति अथैतज्जनयति तदस्य प्रथमं जन्म। पुरुषस्य प्रथमं जन्म अत्र उपपाद्यते। परमात्मा प्रत्येकस्मिन्नपि जीवात्मना सह एव प्रविशति। अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी। एकैकं वस्तु उत्पन्नं भवति चेदपि तस्मिन् परमात्मनः प्रवेशः। यदा प्रवेशः तदानीमेव एतस्य नाम रूपं च आयाति। तावत्पर्यन्तं तत्कृते किमपि रूपं न नामापि न। सः प्रविशति अनन्तरमेव तत्कृते रूपं। पुस्तकं प्रविशति अनन्तरमेव एतस्य पुस्तकस्य कृते एकः आकारः, पुस्तकस्य कृते एकं नाम, सर्वं सिद्धं भवति। सः एकाकी न प्रविशति, जीवेन आत्मना सह प्रविशति। प्रविश्य तस्य कृते नाम व्याकरणं रूपव्याकरणं च करोति। तर्हि यदा एषः जीवः पुरुषः इत्येवं रूपेण भवति तदानीं तदीयप्रक्रियाम् उपपादयति। प्रथमं एतस्य कृते जन्मत्रयं भवति इति प्रतिपाद्य दर्शयति। एक एव अयं पुरुषः, जीवः अयं पुरुषरूपेण भवति लोके। एषः पुरुषः प्रथमं जन्म मातुः गर्भात् प्राप्नोति। मातुः गर्भाद् यत् प्राप्नोति अतः वदति तदस्य प्रथमं जन्म तदैतज्जनयति। मातुः गर्भात् माता जनयति, तत्पूर्वं तस्मिन् मातरि एषः भर्ता सिञ्चति, सेचनं करोति, वीर्यप्रवेशं कारयति। तत् एतस्य परस्तात् भवति इति चेत् यदा वदति अयम् आदितः एव गर्भरूपेण भवति, रेतोरूपेण भवति। रेतोरूपेण यः अभवत् सः तेजः पुञ्जरूपेण सम्भूतः सन् स्त्रियां सिञ्चति। तदेव स्पष्टयति। सर्वेभ्यः अंगेभ्यः तेजस्सम्भूतम् आत्मन्येव आत्मानं बिभर्ति। जीव एव अयम्। एतस्मिन्नेव किमर्थम् ओषधि वनस्पत्यादियुगम् अन्नादिकं भूत्वा आयाति। एषः अन्नरूपेण स्वीकरोति, पाको भवति। तत्र तेजस्सम्भूतिः भवति। तेजसा पक्वं भूत्वा रसतमः भागः एषः
पिण्डविशेषेण रसविशेषेण वीर्यविशेषेण निर्मितः भवति एतस्मिन् पुरुषे। अतः स्पष्टयति यत् सर्वेभ्यः अङ्गेभ्यः तेजस्सम्भूतं। तत्र एतस्य प्रत्येकस्य अङ्गस्यापि पूर्णरूपेण सम्बन्धः, ग्रन्थीनां सम्बन्धः, नरनाडीनां सम्बन्धः, रक्तकणानां पूर्णरूपेण सम्बन्धः। एतेभ्यः सर्वेभ्यः सः सारतमो भागः तत्र निष्पीड्य उत्पादितः भवति, समुत्पन्नः भवति। अतः तत् तेजस्सम्भूतं, तस्य भरणं स्वयमेव करोति, आत्मन्येव आत्मानं बिभर्ति, एवं रूपेण तद्भवति। तत् यदा स्त्रियां सिञ्चति अथ एतत् जनयति। केवलम् अनेन जन्म न भवति, एतस्य सेचनं भवेत्, तदानीमेव तत्र जन्म इत्याकारकं शक्यं। नाम पिण्डीभावः इत्याकारकः शक्यः, मूर्तिभावः इत्याकारकः समारब्धो भवति। मूर्तिभावो भवति, समारब्धो भवति, मूर्तिभावं प्राप्य तस्मात् जनयति। तदेव एतस्य पुरुषस्य प्रथमं जन्म। तदत्र सुबोधिन्यां भाष्यकाराः उपपादयन्ति, अतीते अध्याये परमात्मा समष्टिपुरुषप्रभृतिदेवादिव्यष्टिपुरुषान्तमिदं ससर्ज। पूर्वस्मिन् अध्याये समष्टिपुरुषादारभ्य हिरण्यगर्भादारभ्य देवादीनांच सर्वेषां देव तिर्यङ् मनुष्य स्थावर रूपेण विद्यमानानां मध्ये देवादिरूपेण सृष्टिप्रक्रियां पुरुषान्तं भवति इत्येवं रूपेण उपापादयति। पुरुषान्तस्य सर्वस्यापि सृष्टिर्भवति। तर्हि पुरुषस्य सृष्टिः कथं भवति? एषः परमपुरुषः पुरुषस्य सृष्टिं कथं करोति? यत् एषः अनुप्रवेशं कृत्वा सर्जति। कस्य? हिरण्यगर्भादारभ्य पुरुषान्तस्यापि सृष्टिः, सर्वत्रापि सः स्वयं अन्तः प्रविशति। अन्तः प्रविश्य तस्मात् सर्जनं करोति। अत एव परमपुरुषात् सृष्टिः इत्युच्यते। अन्यथा परमपुरुषः किं करोति? सः प्रविश्य सर्जनं करोति। पुरुषं एकाकिनं न त्यजति, तेन सहैव भूत्वा तदीय कर्मानुगुणं तं तत्र वर्धयति, सृष्ट्यादिकं कृत्वा अग्रे वर्धयति। अतः तत् स्पष्टयति अत्र अनुप्रविष्टश्च अयमेषु सर्वात्मतया इत्युक्तम्। अनुप्रविष्टः सर्वात्मतया भवति। यद् अनुप्रवेशं कृत्वा स एव तदात्मत्वेन रूपेण भवति। अत्रापि अनुप्रवेशं तत्रापि अनुप्रवेशं करोति। मुख्यरूपेण विद्यमानः कः इति चेत् स एव। कः? परमात्मा। सः प्रधानो भवति चेदेव खलु जीवं नियन्त्रितुं शक्नोति। जीवस्य कृते तत्कर्मानुगुणं भोगादिकं योजयितुं शक्नोति। अतः सः सर्वात्मतया तत्तदात्मतयापि अवतिष्ठते इत्युक्तम्। अथ यथावस्थित आत्मतत्त्वम् अविजानतो जन्म परम्परां दुःखैकबहुलां विजानतः ततो विमुक्तिं च निरूपयन्नुपक्रमते। आत्मतत्त्वं यथावस्थितम् अविजानतः। यथा वर्तते आत्मतत्त्वं तथा वयं न जानीमः। अतः अस्मत्कृते संसारे दुःखादिकं भवति। यथा वर्तते तथैव वयम् आत्मानं जानीमः, तर्हि अस्मत्कृते अनन्तरं
संसारं दुःखरूपं न भवति, दुःखरूपं न भवेत् खलु। अतः आत्मतत्त्वस्य रहस्यं ये परं न जानन्ति तत्तादृशस्य कृते आत्मतत्त्व अविजानतः, यथावस्थित आत्मतत्त्व अविजानतः किं वदति, जन्म परम्परं परां दुःखैकबहुलां विजानतः। आत्मतत्त्वस्य रहस्यं न जानाति, अतः जन्म परंपरा या वर्तते सा दुःखैकबहुला, सर्वत्रापि दुःखमेव। आत्मतत्त्वं न जानीमः वयम्, अतः अस्मत्कृते संसारः दुःखमयः भाति। सर्वं पश्यन्तु, यं कमपि पृच्छन्तु, सा वदति दुःखसागरमेव वदति, दुःखसमुद्रमेव निरूपयति। यस्य कस्यापि गृहस्य पुरस्तात् उपविश्य आप कैसे है, कथं वर्तते इत्येवं रूपेण पृच्छन्ति, बहिस्तात् यद्यपि वदन्ति अहं सुखी इति, परन्तु अन्ततो गत्वा उपविश्य पृच्छामः चेत्, अन्तरङ्गवचनादिदृष्ट्या पृच्छामः चेत् सोऽपि दुःखसागरमेव उपवर्णयति, अन्योऽपि दुःखसागरमेव उपवर्णयति, स्वयमपि दुःखसागरमेव उपवर्णयति। अतः अयं संसारः दुःखैकबहुलः। बहुलं दुःखं, दुःखे बाहुल्यं, दुःखम् एकमेव बहुलरूपेण भवति। सुखं तत्र तत्र किञ्चित् किञ्चित्, तत्तादृश किञ्चित् सुखार्थं वयं बहुलं दुःखमपि अनुभोक्तुं सिद्धाः। एवमेव खलु कुर्मः। अत्यल्पसुखार्थं विवाहं कुर्मः, अत्यल्पसुखार्थं यानादिक्रयणं कुर्मः, अत्यल्पसुखार्थं गृहभवनादिनिर्माणं कुर्मः, अत्यल्पसुखार्थं कमनीय कनकादिकं रजतादिकं वस्तुआदिकं निखिलमपि मोबैल् इत्यादिकं सर्वमपि क्रयणं कुर्मः। परन्तु क्रयण अनन्तरं तत्परम्परायां तद्रक्षणे, तत्संवर्धने, तदापीडने, तदुपयोगे सर्वत्रापि दुःखमेव। सुखमिव भाति। अतः आत्मतत्त्वं ये परं न जानन्ति, आत्मतत्त्वम् इदम् इत्थम् एतादृशम् इत्येवं रूपेण न जानन्ति, नाम आत्मतत्त्वं एतस्मात् शरीररूप अचित्तत्वात् सर्वथा भिन्नम् इति यावत्पर्यन्तं न जानीमः, शरीरमेव आत्मा इत्येवं रूपेण भावयन्तः, एतस्मिन् मनुजलोके एव जीवनं यद्वर्तते सुखभोगादिकं तदेव स्वर्गसुखम् इत्येवं रूपेण भावयन्तः अनुवर्तामहे, तावत्पर्यन्तम् एतादृशं परिज्ञानम् अस्मत्कृते न भवति। अतः यथावस्थित आत्मतत्त्वज्ञानं ये परं न प्राप्नुवन्ति तेषां कृते अयं संसारः दुःखैकबहुलः। यदा च आत्मतत्त्वविज्ञानं भवति तदानीं संसारं दुःखमयमपि न भवति। किमर्थं दुःखमयं दुःखबहुलं न भवति इति चेत् तत्र सः स्पर्शमेव न प्राप्नोति, अस्पृष्टस्पर्श इव तत्र भवति। तूष्णीं सर्वथा तस्मात् विरक्तः भवति। ये परं विरक्तभावेन भवन्ति तेषां कृते संसारः दुःखमयो न भवितुमर्हति। अतः स्पष्टयति यथावस्थित आत्मतत्त्वम् अविजानतः जन्म परंपरा दुःखैकबहुलां विजानतः ततो विमुक्तिं च निरूपयन् उपक्रमते। जन्म परंपरा तो दुःखबहुला, आत्मतत्त्वज्ञानम् आयाति चेत् तदानीम् एतत् दुःखबहुलरूपेण भवति इत्येवं रूपेण विजानाति। अतः विमुक्तिं तस्मात् निरूपयति। विरुक्तिः कदा भवति? आत्मतत्त्वविज्ञानात् भवति। अतः आत्मतत्त्वविज्ञानम् अत्र निरूपयति। कर्मगत्या इतो लोकात् अमुं लोकम् अमुष्मात् इमं च लोकम् असकृत् पर्यटन् अयं पुरुषः आदितः
प्रथमं गर्भो भवति सः लोकात् लोकान्तरम् अटति कथं कर्मानुगुणं मदीय प्रारब्ध कर्मानुगुणं मया यत् कृतं तदनुगुणत्वेन रूपेण मत्कृते इदानीं एतस्मिन् लोके भवति अग्रिमे जन्मनि अपरस्मिन् लोके भवति अग्रिमे जन्मनि ततोपि देशान्तरे भवति ततोप्यग्रे कदाचित् जलस्थावराद्यन्तः भूगर्भादिषु कुत्रचित् भवति को जानाति मदीय कर्मानुगुणत्वेन रूपेणैव मत्कृते जन्म परंपरा भवति इति तु स्पष्टरूपेण ज्ञायते अतः स्पष्टयति इतः अमुं लोकम् अमुष्मात् इमं लोकम् इति असकृत् पर्यटन् बहुवारम् एतन् मानवलोकमेव कतिवारम् आगतवान् इति न वक्तुं शक्यते तावद्वारम् आयाति आगच्छति औषधि वनस्पति रूपेणैव भूत्वापि मृतो भवति ततोप्यग्रे भूत्वा धान्यादि रूपेण भूत्वा मनुष्यस्य देहं प्रविश्यापि मृतो भवति देहस्य मनुष्यस्य प्रवेशं कृत्वा देहं प्रविश्य तत्र तेजः पाकादिकं भूत्वा तत्र सुदृढ तेजो वीर्यरूपेणापि भवति केचन एव भवन्ति खलु अन्ये सर्वेपि निर्गच्छन्ति यावत् अन्नं भुक्तं तावत् सर्वमपि समर्थं वीर्यस्वरूपं प्राप्नोति वा न सर्वं तु निर्गतं भवति तेषां कृते तावदेव जन्म अतः असकृत् एवमेव पर्यटनं कुर्वन् कदाचिदेव तत्तादृशं स्वरूपं तत्सादृशं स्वरूपं प्राप्य मातुः गर्भं प्रविशति इति कृत्वा प्रविष्टं निखिलमपि जन्म प्राप्नोति इत्यपि न तत्रापि कश्चिदेव जन्म प्राप्नोति कुत्रचित् द्वयं ट्विन्स् भवति चेत् कुत्रचित् त्रयं तावदेव भवति खलु ततोप्यधिकं तु न भवति यावत् सामर्थ्यं तावदेव तदपि कर्मानुगुणम् अन्यत् सर्वं तु प्रनष्टमेव भवति अपगतं भवति च्युतं भवति व्यर्थं भवति पुनः तस्य जन्म परंपरायां कदा आगमनम् इत्येव वक्तुं न शक्यते वर्षो भूत्वा नाम जलस्वरूपं प्राप्य पुनः अभ्ररूपेण मेघरूपेण उपरिष्टात् गत्वा तत्र स्थित्वा तत्र पुनः प्रवर्षरूपेण आगमनम् एतेषां लोकात् लोकान्तरं गमनं प्रवर्षरूपेण आगमनं तत् कियान् कालं प्राप्नोति इति वक्तुमेव न शक्यते एवं रूपेण सतत परंपरायां यते जन्मादिकं प्राप्य एवं रूपेण भवति तत्तु तदीय कर्मानुगुणरूपेण भवति अतः स्पष्टयति लोकात् इमं लोकम् इति असकृत् आवर्तनं कुर्वन् पर्यटनं कुर्वन् अयं पुरुषः सर्वादौ गर्भो भवति आदितः गर्भो भवति तावत्पर्यन्तमन्वयः गर्भात्मना भवति कोऽसौ गर्भः यदेतत् प्रसिद्धं रीतः गर्भः कायं यत् प्रसिद्धरूपेण लोके वर्तते रेतः इत्येवं रूपेण तदेव तद् रेतः एव बीजं तस्य बीजं भावि शरीरस्य बीजं यत् भविष्यति पुरुषरूपेण पांचभौतिक शरीररूपेण अवतरति तस्य तत् स च गर्भः नाम बीजं तद्बीजं भवति इत्यर्थः बीजं कुत्र उत्पन्नम् अत्रैव उत्पन्नं बीजं कुत्र उप्यते तत्र स्त्रियाम् उप्यते वपनं क्रियते बीजस्य क्षेत्रे वपनेन सस्यमारोहति बीजस्य स्त्रियां वपनेन तत्र पुरुषः समुत्पन्नो भवति इत्यर्थः भाविनः शरीरस्य कृते एतत् बीजं भवति भुक्त अवशिष्टेन कर्मणा अमुष्मात् लोकात् इमं लोकम् अनुपतन्
वृष्ट्यादिक्रमेण अन्नं संगत्य तेन भुक्तेन परिणतेन पुरुषशरीरं अनुप्रविष्टो रेतः तद् रेतः बीजं मिथ्याकारकं पुरुषस्य शरीरं प्रविशति। प्रथमं पुरुषशरीरात् स्त्रीशरीरं गच्छति। बीजं गर्भः पुरुषशरीरं कथं प्रविशति इति चेत् अन्नादिद्वारा प्रविशति। अन्नादिकं कस्मात् आगतं? वृष्ट्यादिना तत्र समुत्पन्न जलादिभ्यः सस्येभ्यः समागतं भवति। अतः स्पष्टयति एषः जीवः स्वकीय प्रारब्धकर्मानुगुणम् एतल्लोकात् तल्लोकं तल्लोकात् पुनः एतल्लोकम् एतल्लोकात् अपरं लोकम् अपरलोकात् पुनः एतल्लोकम् इत्येवं रूपेण असकृत् पर्यटनं कुर्वन् अन्ततो गत्वा किं भवति? मेघो भूत्वा अभ्रं भूत्वा प्रवर्षति। तद्दर्शयति अत्र वृष्ट्यादिक्रमेण अन्नं भवति। वृष्ट्यादिक्रमेण संगत्य सम्यक् योगं प्राप्य वृष्टिरूपेण अवतरणमिति चेत् तत्रापि योगः भवेत्। सर्वे तु वृष्टिरूपेण अवतरिताः भवन्ति इति वक्तुं न शक्यते। अवतरिताः सर्वेपि ओषधिरूपेण भवन्ति इत्यपि न वक्तुं शक्यते। अवतरितेषु जलादिकं तु अन्यत्र स्रवति गच्छति। केचन गड्डूषादिकं कृत्वा विसर्जयन्ति, केचन मलमूत्रादि प्रक्षालनं कृत्वा विसर्जयन्ति, केचन पीत्वा मूत्रादिद्वारा बहिर्निस्सारयन्ति, केचन तु स्नानादिकं कृत्वा निस्सारयन्ति। किञ्चित् जलादिकं तु प्रवाहरूपेण इतः ततः ततः तस्मात् तस्मात् अन्यथा इत्येवं रूपेण गत्वा निर्गच्छति। किञ्चित् जलं तु अमृतरूपेण प्रवाहं कृत्वा प्रवाहरूपेण गत्वा ये परं स्नानादिकं कुर्वन्ति तेषां सर्वेषां पापादिकं निरस्य तत्कृते अनुकूलरूपेणापि भवन्ति गङ्गादिरूपेण प्रयागादितीर्थक्षेत्रादिरूपेण। अतः जलस्यापि विभिन्ना गतिः। प्रवर्ष्टं सर्वमपि जलं बीजरूपेण भवति, ओषधिवनस्पत्यादिरूपेण भवति इत्यपि वक्तुं न शक्यते। तद्बीजम् ओषधि तत्र जलेन अधस्तात् समागत्य तत् बीजादिरूपेण स्वरूपं प्राप्य एतस्य पुरुषस्य अन्तः प्रवेशं करोति। अतः तद्दर्शयति अत्र। पश्यन्तु, भाविनः भुक्त अवशिष्टेन कर्मणा अमुष्मात् लोकात् इमं लोकम् इति अनुसृत्य पतनं तदीय कर्म अनुसृत्य तत्र लोकेषु पतन् अग्रे वृष्ट्यादिक्रमेणापि अनुपतति। तद् अनुपतितम् अन्नं संगत्य क्रमेण अन्नं संगत्य अन्नरूपेण भूत्वा तेन एतस्य कृते भोगः भवति। भोगो भवति भुक्तम् अन्नं पुनः तत्र तेजःपुञ्जादि सम्बन्धेन परिणामं प्राप्नोति। भुक्तेन परिणतेन वैश्वानराग्निना सम्बन्धं प्राप्य तद्भुक्तम् अन्नमपि पूर्णरूपेण विलयं प्राप्य सामर्थ्यरूपेण अवतरितं भवति, सृष्टं भवति। अतः स्पष्टयति भुक्तेन परिणतेन द्वारा पुरुषशरीरमनुप्रविष्टो रेतः। तद्वारा एव तत् पुरुषशरीरं प्राप्नोति रेतः। संश्लेषमनुप्रपन्नः तत् भाविव्यक्तजन्मारम्भक गर्भस्थितिमाप्नोति। अग्रे पुरुषरूपेण व्यञ्जितं भवति। कुत्र? मातुः गर्भे। मातुः गर्भप्राप्तिपर्यन्तम् अयं पुरुषः इति न अभिव्यक्तो भवति। तत्रापि झटिति न भवति। मासत्रयं वा मासद्वयं वा भवेत्, तदनन्तरमेव
पुरुषाकारं प्राप्तं स्कैन् कृत्वा वदन्ति खलु लघु लघु पादादिकं वर्तते उदरं वर्तते शिरः एतावत् वर्तते मिलिमीटर् वर्तते मिलि एवं रूपेण वदन्ति खलु हस्तः एवं वर्तते अङ्गुली पञ्चकमपि अस्ति तदपि निर्णयं कृत्वा वदन्ति अतः शिशुः आरोग्यसम्पन्नः नाम सर्वावयवसुन्दरः इत्येवं रूपेण उपपादयन्ति तत्तादृशं स्वरूपं तु तत्प्रवेशानन्तरमेव प्राप्नोति अतः स्पष्टयन्ति अग्रे मातुः गर्भे अभिव्यज्यमान पुरुषाकारस्य कृते इदं मूलम् अतः तदेव स्पष्टयन्ति अत्र पश्यन्तु संश्लेषमापन्नः आपन्नः सन् भावि व्यक्त जन्म भावी व्यक्तं जन्म भवति इदानीं तु अव्यक्तं जन्म पुरुषशरीरे यावत् पर्यन्तम् अस्ति वीर्यरूपेण तदानीं तस्य व्यक्तं जन्म नास्ति मातुः गर्भप्रवेश अनन्तरमेव तत्कृते व्यक्तं जन्म भवति प्रवेशानन्तरम् इत्येतत् बहु किञ्चित् दिनानन्तरं तत्रापि पाकः भवेत् तदनन्तरमेव संयोज्य तत्तादृशं स्वरूपं प्राप्नोति गर्भं प्रविश्य तदेव वदति मासत्रयेण तद्भवति इत्येवं रूपेण अग्रे तत् व्याख्याने उपपादयन्ति तेन भुक्तेन संश्लेषमापन्नः सन् भावि व्यक्त जन्म आरम्भक गर्भस्थिति जन्म अस्ति खलु पुरुषस्य अग्रे तस्य आरम्भक गर्भस्थितिः तदपि नाम पिण्डरूपेण किञ्चित् स्वरूपम् इत्यर्थः ततः तत्तादृशं गर्भस्थितिं सः प्राप्नोति इत्यर्थः प्राप्नोति तदेतद्रेतः तदेतत्सर्वेतः सर्वेभ्यो अङ्गेभ्यः तेजस्सम्भूतमात्मन्येवात्मानं बिभर्ति पश्यतु तदेतत् कर्मगत्या वृष्ट्यादिक्रमेण समापतितजीवगर्भं रेतः रेतः रेतसि जीवः गर्भरूपेण भवति अतः जीवगर्भं रेतः इत्येवं रूपेण वदति सर्व अवयवेभ्यो अन्नरसेभ्यः समुद्भूतं सारांशम् आत्मगर्भत्वात् आत्मानम् आत्माभिमानगोचरीभूत देहारम्भकत्वाद्वा आत्मानम् आत्मन्येव स्वशरीरे एव बिभर्ति आत्माभिमानगोचरीभूत देहस्य आरम्भकः यावत्पर्यन्तं देहोत्पत्तिर्न भवति तावत्पर्यन्तम् अहम् अहम् इत्येवं रूपेण भावः न भवति नायाति तत्कृते इदम् आरम्भकं स्थानं यत् आत्मा अभिमानः गोचरी भवति देहारम्भे देहः आरब्धः चेत् तदानीम् अयं देहः मम इति भवति तस्य रक्षणार्थमेव अयं जीवः शिशुः यद्यपि विवेकसम्पन्नः नास्ति तथापि तत्तादृशं विवेकं तु प्राप्नोत्येव आत्मनः शरीरस्य तु रक्षणं कर्तव्यं विना अदनं न भवति अतः यस्य कस्यापि प्रेरणा विनैव शिशुः रुदति रुदन् कथमपि मातुः स्तनम् अधिगच्छति अधिगत्य क्षीरादिकं पिबति तृप्तो भवति स्वपिति यावत्पर्यन्तं तत् न प्राप्नोति तावत्पर्यन्तं तु न परित्यजत्येव अतः देह अभिमानमेव तदानीं भवति देहाभिमानस्य कृते इदं मूलस्थानम् अतः स्पष्टयन्ति अत्र आत्माभिमानगोचरीभूत देहस्य आरम्भकम् इदम् पितुः गर्भात् आशयात् यत् बहिरायाति तत् आरम्भकम् इत्यर्थः अतः आत्मगर्भत्वात्
आत्मन्येव आत्मानं बिभर्ति स्वशरीरस्य धारणं स्वस्मिन् स्वयमेव करोति अनन्तरमेव जलपानादिद्वारा क्षीरपानादिद्वारा आत्मधारणं भवति मातुरुत्सङ्गप्रवेशानन्तरं तु मातुः अन्नपानादिकम् एतस्य कृते अन्नपानादिकं भवति एवमपि भवति अंतर्विद्यमान शिशुपिंडस्य कृते किमपि संस्कारादिकं देयम् औषधोपचारादिकं देयं तदपि मातुः द्वारा एव दीयते अतः माता धारयति चेदेव तत् शिशुः अङ्गीकृत्य तस्मात् जीवति एवं रूपेण भवति तत् अतः वदति आत्मन्येव स्वशरीरे एव बिभर्ति तदेतद्रेतः आत्मन्येव आत्मानं बिभर्ति इत्येवं रूपेण विद्यमानः सः रेतः पुरुषशरीरात् बहिर्निर्गत्य स्त्रियां सिञ्चति तद्दर्शयति अत्र तदेतद्रेतो यथा स्त्रियां सिञ्चति कीदृश्यां सिञ्चति ऋतुमत्यां स्त्रियां ऋतुमती नास्ति तत्स्त्रियां सिञ्चति चेत् तस्य कोऽपि किमपि प्रयोजनं नास्ति तत् जीवत्येव न पुनः मरणमेव अधिगच्छति स च गर्भः व्यर्थो भवति अतः ऋतुमत्यां स्त्रियां सिञ्चति तदानीमेव अथ अनन्तरं येन जनयति येन अत्यन्तं समीपे विद्यमानं तत् रेतः इत्याकारकं गर्भस्य जनिं करोति जनयति पिता स्वशरीरे रेतो गर्भात्मना अवस्थितं रेतो रूपेण अवस्थितं तदस्ति खलु तत् स्त्रियां सिञ्चति तदानीं जनयति तदस्य पुरुषशरीरे रेतो गर्भात्मना अवस्थितस्य पुरुषशरीरे रेतो गर्भारूपेण वर्तते तत्तादृशस्य तस्य पुरुषस्य ततो निर्गमनं निर्गत्य स्त्रियां प्रवेशः निर्गमनेन अभिव्यक्तेः रेतस्सेक एवायं प्रथमं जन्म रेतसः यः सेकः सेचनं तदेव अस्य पुरुषस्य प्रथमं जन्म तदस्य प्रथम उपजनिः इत्यर्थः एवञ्च पुरुषो हवायमादितो गर्भो भवति तद्रेतः तदेतत्सर्वेभ्यो अङ्गेभ्यस्तेजः सम्भूतात्मानं बिभर्ति तद्यदा स्त्रियां सिञ्चति यथेन तद्रजति तस्य प्रथमं जन्म तत्स्त्रिया आत्मभूयं गच्छति यथा स्वमङ्गं तथा तस्मादेनाङ्गहिनस्ति सास्यैदमात्मानम् अत्र गतं भावयति अन्नपानादिना स्त्रिया तत् आत्मभूयं गच्छति सा तत् रेतोरूपं गर्भं स्वस्मिन् आदरेण उपादाय आत्मीयतां भावयति पश्यतु गर्भः एतस्य नास्ति अन्यस्माद् आगते तस्मिन् आत्माभिमानम् आत्मीयभावः मदीयः इत्येवं रूपेण भवति गृहे माता स्वशिशुं स्वपुत्रम् आत्मीयं भावयति वस्तुतः सः आत्मीयः नास्ति अन्यस्माद् आगतः एव आगतम् आत्मीयं कदा करोति इति चेत् 9 मासपर्यन्तं स्व उदरे पोषयति खलु अनन्तरमेव सः आत्मीयः भवति गुरुकुले अध्ययनार्थम् आगतः छात्रः अपि सततम् अध्ययनं प्राप्य
गुरोः सन्निधाने स्थित्वा तत्कृपा परिवाहेन परिपूतः अयं छात्रः गुरुकुलस्य आत्मीयो भवति, गुरोः आत्मीयो भवति, अन्यथा आत्मीयता न याति। एकस्मिन्नेव प्रकोष्ठे स्वकीय जीवनं निर्वहन्तः परस्परं मित्राणि भूत्वा स्वतः एतेपि आत्मीयाः भवन्ति। अतः वदन्ति खलु मम आत्मीय मित्रं, मम आत्मीय सुहृत्, अति समीपस्थः, तत्सर्वापेक्षयापि सामीप्यं शिशोः गर्भे मातुः सामीप्यं। कियत् सामीप्यमिति चेत् स्वकीयं रक्तं रसं देहस्य ग्रन्थ्यादिकं नरनाड्यादिकं निखिलमपि तत्कृते योजयति। तादृशं योजनम् अन्यः कः कुर्यात्? अतः सम्पूर्णरूपेण तत्कृते समर्प्य आत्मीयभावेन तं पिण्डं वर्धयति, शिशुरूपेण तत्कृते आकारं प्रयच्छति, पोषणादिकं करोति। अतः तत् स्पष्टयन्ति तत् स्त्रियाम् आत्मभूयं गच्छति। कथम् इति चेत् तत्कृते उदाहरणमपि दर्शयति। यथा मत्कृते मदीयं करः, मदीयं शिरः, मदीयं चक्षुः, मदीयं घ्राणं, मदीयं मुखं, मदीयं पादद्वयं निखिलमपि मत्कृते आत्मीयं भवति, तथा तत् स्वस्य अङ्गमेव भवति। नाम मम करचरणादीनां परिरक्षणं यथा अहं करोमि, तथा माता स्व उत्सङ्गे विद्यमानं तत्पिण्डं स्वस्यैव अङ्गमिति सम्भाव्य तस्य परिरक्षणं करोति। यावत् एतेषाम् अङ्गानां कृते उपचारादिकं करोति, तावत् तदपेक्षया अधिकम् उपचारादिकं पोषणादिकं तस्य बहिस्तात् आगतस्य तस्य पिण्डस्य कृते करोति। अतः वदति श्रुतिः तत् आगतं रेतः आत्मभूयं गच्छति, यथा स्वमङ्गं तथा स्वस्य अङ्गवत् भवति। तत् स्त्रियाम् आत्मभूयं गच्छति, तस्मादेन आत्मभूयं भवति चेत् तस्य हननं न करोति, तस्य हानिर्न भवति, ताडनमपि न करोति। इसलिए गुरुकुल में आके छोड़े हुए कोई बच्चे को छोड़ते हैं तो तब वो पोषक लोग बोलते हैं कि आपका बेटा जैसा इसको देख लीजिए। उसका अर्थ क्या है? आपका बेटा को तो आप नहीं मारेंगे, टोकेंगे, ठोकेंगे, तो ऐसा हमारे बच्चे को भी आप नहीं ठोकिए, रोकिए, मारिए, नहीं मारिए, ऐसा है ना। तो बहिस्तादागतमपि स्वमङ्गं भवति चेदेव तत् भवितुमर्हति, अन्यथा तु न। अतः सा माता आगतं तत् आत्मभूयमभूत्, अतः न हीनस्ति। अतएव वदन्ति आत्मभूयं भवति अतः न नाशयति, अतः गर्भपातादिकं न कर्तव्यम् इत्येवं रूपेण आदेशादिकमपि श्रुतिः वदति। अतः नाम गर्भपातः इति चेत् आत्मनाशः एव। आत्मभूयमभूत् तस्य नाशः इति चेत् स्वस्यैव नाशः खलु, स्वस्य अङ्गस्यैव नाशः। अतः आत्मभूयं भवति, अतः येनां सा स्त्री न हीनस्ति, न नाशयितुं प्रवृत्ता भवति। यतोहि आत्मीयभावः आगतः, स्वस्मिन् प्रविष्टा चेत् आत्मीयभावः आगतः। सा अस्य एतम् आत्मानम् अत्र गतं भावयति। वो बहिस्तात् आगतमिति न भावयति, अत्रैव सः समुत्पन्नः इत्येवं रूपेणैव भावयति सा। यद्यपि अत्रैव सः समुत्पन्नः न, अन्यस्मात् आगत्य तत्र रूपम् प्राप्तः। तस्मात् आगतस्य वृद्धिं एषा करोति, पोषणं करोति, योजयति, बोधयति, नोदयति,
स्वकीयं कष्टं कार्पण्यादिकं सहनं कुर्वन्नपि तस्य प्रवर्धनं करोति सा तस्य पिण्डविशेषस्य अतः आत्मगतं भावयति अतः एव सा एतम् आत्मानं स्वस्मिन्नेव गतम् उत्पन्नम् अन्यस्मात् आगतमित्यपि न भावयति आत्मनि एव गतम् इत्येवं रूपेण भावयति अतः सा भावना ही अत्यन्तम् उत्कृष्टा अतः आत्मभूया भवति सा तत्र भाष्यं सुबोधिनी समुचित अन्नपानादिना तदेव खलु न तत् योनौ सिक्तं रेतः योनौ रेतः सिक्तं भवति श्रावितं भवति तद्रेतः तस्याः स्त्रियाः आत्मभूयम् आत्मभावं प्राप्नोति ततो आत्मभावं प्राप्नोति चेत् आत्मात्मीयमभूत् पृथक् भावं न भवति अतः तदुक्तं ततो अपृथक् भावं प्राप्नोति पृथगेव न भवति तत् तथा तिष्ठति तदङ्गात् अविभागेन अवस्थितं तस्य गर्भाशये तस्य अङ्गात् विभागमेव न प्राप्नोति तथा अवस्थितम् इति यावत् आत्मभूयं गच्छति कथं यथा स्वमङ्गं तथा यथा स्वकीयम् उदरादि अङ्गं भवति तथा तदपि एकम् अङ्गरूपेण भवति तत्र इत्यर्थः तस्मादेव अङ्गाव्यतिरेकभावात् अङ्गव्यतिरेकभावो नास्ति न व्यतिरेकः अव्यतिरेकः अंग अव्यतिरेक भावात् सह गर्भः येनां न हि नस्ति अन्यथा अन्तः आगतोपि एतस्यापि हननं कुर्यात् अन्यत् किमपि अस्माकम् अन्तः गच्छति तद् विरुद्धं भवति तर्हि तस्य तत् अस्मान् न हि नस्ति अविरुद्धं चेदेव तत् अस्मासु भवितुमर्हति आत्मभावं प्राप्नोति एवं तस्मात् आगतमपि तत् एतस्मिन् प्रविश्य एतस्याः मातुः अपि हननं तत् न करोति येनाम् अन्तर्वत्नीं न हि नस्ति न पीडयति अन्तः तत् सुखेन वर्धते तत्र सा अस्य भर्तुः आत्मानमेव अत्र सोदरे सा भर्तुः आत्मानमेव अत्र गतं भावयति भर्ता स्वामेव अत्र प्रवेशितवान् इत्येव अतएव वदन्ति खलु आत्मा वै पुत्रनामासि पिता पितुः आत्मा एव पुत्ररूपेण भवति किमर्थमिति चेत् पितुः आत्मा एव मयि प्रविष्टः इति सा भावयति माता अतः स्पष्टयति सा भावयति विभाव्य एवं विभाव्य तं गर्भं समुचित अन्न सेवनेन यथा बहिः अपि भर्तुः सेवनं करोति सा अन्नपानादिना अन्तरेव आगतः चेत् तत्कृते अपि तदीयसेवादिकं करोति अतएव वदन्ति अपि गृहे अन्तर्वत्नी अभवत् चेत् गर्भिणी अभवत् चेत् झटिति वदन्ति आप नहीं खाएंगे नहीं पिएंगे तो ये अंदर मर जाएगा तुम्हारा भर्ता मर जाएगा ऐसा बोलेंगे तो तुरंत वो जागृत हो जाए मेरा कुछ भी हो परंतु मेरा अंदर जो आया आत्मा उसका तो नाश नहीं होना मेरा पुत्र का तो शिशु का तो नाश नहीं होना इसलिए तुरंत जो भी दवा जैसे भी हो कितना भी कड़वा हो दे देंगे तो वो दे देगी तद्वारा तस्य पोषणादिकं करोति अतः विभाव्यैव समुचितम् अन्नसेवनेन अन्नादिसेवनेन तस्य आत्मनः रक्षणं संरक्षणं सम्यक् रक्षणं सा करोति इति भावः तत् स्त्रिया आत्मभूयं गच्छति यथा स्वमङ्गं तथा तस्मादेनां न हि नस्ति सास्यैतमात्मानम् अग्रगतं भावयति अग्रे सा भावयित्री भावयितव्या इत्यादि मंत्रः तदग्रिमे वर्गे आलोकयामः।